हिरण्यवर्णममलं समिदविशतमुखम्। ॐ वैश्वानराय विद्महे विरूपाख्याय धीमहि तन्नो बह्निः प्रचोदयात्। वैश्वानराय विद्महे विरूपाख्याय धीमहि तन्नो बह्निः प्रचोदयात्। ॐ वैश्वानराय विद्महे विरूपाख्याय धीमहि तन्नो बह्निः प्रचोदयात्। दक्षिणे च ब्रह्माणम् उत्तरे फलितापनयनम् पञ्चागोदो परितरणम् पूर्वे उत्तरार्धे दक्षिणे पूर्वार्धे पश्चिमे उत्तरार्धे उत्तरे पूर्वार्धम्। ॐ पवित्र ब्रह्मादेशे गिरिकोश तरुणानि पवित्रचाग्न्यन्तर्गर्भते तरुणे पुण्यं पात्रम् राज्यताले चरस्थले समाजनसता पल्यासम् आदितवात्रप्रसोत्रमाणि कृते समितासः उपजमानवशास्त्रवाः अज्यगर्भ्यं चरुणमिति विहतं गुणः एतन्नासत्य तन्नमासत्यता पवित्रम्। ॐ रक्षणं स्थापयित्वा एतारेण विज्ञानः पवित्राह्या ॐ आज्यत्य वासनमग्ने चरतवासनः परित्राभ्या माजत्पवनं चरोत्प्रथमं वृक्षणप्रथमम् अज्यावेक्षणम् सभ्यहस्ते प्रक्षिणं पात्रम् अपवित्र गृहीत्वा ईशानकुशधरभ्य दक्षिणे क्रमेण तदङ्गं पर्यक्षण प्रणीतया पवित्रस्थापनं दक्षिणजानो भूमिपत्ये ब्रह्मणते श्रवणाघरराज्यभूमो जुह्वायामि। ॐ प्रजापतये स्वाहायदं प्रजापतये। ॐ इन्द्राय स्वाहायदं। ॐ अग्नये स्वाहायदं। ॐ सोमाय स्वाहायदं सोमाय। ॐ स्वस्ति स्वस्ति पुण्याहं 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 यजोताको ब्राह्मणेभ्यः सोमत्राज्ञ प्रजानां शान्तिर्भवतः। गोत्रस्य काश्यपस्य गोत्रस्य सञ्जीवदेव शर्मः तस्य धर्मपत्न्यः सन्तोषे देव्यैः उभयो दम्पत्यः सत्कर्मफलप्राप्त्यै गोचरे वा लविलग्नवादे ग्रहा अनिष्ट सूचका तेषां शान्त्यर्थे जे जे ग्रहा शुभफलसूचका तेषां प्रीतये गणपत्यादि नानादेवता स्पष्टदेवताय सुमन्त्रेण जप होम तर्पणे मार्दवे पूर्वकः होम कर्मारम्भ कृत यदा तथा तारपार ग्रह नक्षत्राणा अमृतजग सर्वे नवग्रहं रूपेण कर्ता फलदा शुभं भवन्तो शुभं भवन्तो शुभानेरे भवन्तः। पुनः ध्यानम्। ॐ मुक्ता विद्युम्रापितनीलधवलं छायायि मुख्यं मुरै युक्ता बिन्दुनिबन्धरत्नमुकुटा तत्तार्थवन्नात्मिकाम् गायत्री वरदां मयाङ्कुशकसा शूलं कपालं गुणं शङ्खं चक्रमथारविन्दजुगलं हतेर्वहन्ते भजे। ॐ भूर्भुवस्वः अग्निदेवाय भक्तिपुष्पं प्रियन्ताम्। ॐ भो इति मन्त्रस्य प्रजापतिऋषि गायत्री छन्द वायुदेवता महाभारती होमे विनियोग। ॐ भो स्वाहा भवः। ॐ सो इति मन्त्रस्य प्रजापतिऋषि अनुष्टुप् छन्द सविता देवता महाभारती होमे विनियोग। ॐ सो स्वाहा सौसज्याय। ॐ भूर्भुवः इति मन्त्रस्य प्रजापतिऋषि गायत्री उष्णिक अनुष्टुप् छन्दांसे अग्निर्वायु सूर्य देवता महाभारती होमे विनियोग। ॐ भूर्भुवः स्वाहा अग्नि वायु सूर्येभ्यः। ॐ रक्षणव बालगहन। प्रख्यामि वैष्णवान् रक्षहनव बलग्रहान् वैष्णवान् रक्षणव बलगहान विष्णुनामि वैष्णवान् रक्षणव बलगहन पर्जहामि वैष्णवान् वैष्णव वैष्णव वैष्णवतः। ପୁନଃ ଅକ୍ଷତ ଉପରେ ପକେଇଦେଲେ। ନା, ଚେୟାର କଣ? ଓଂ ପର୍ବେ ରକ୍ଷନ୍ତ ଗୋବିନ୍ଦ ଉପରେ ପର୍ବେ ରକ୍ଷନ୍ତ ଗୋବିନ୍ଦ ଅଗ୍ନେୟାଂ ଗରୁଡ଼ଧ୍ୱଜାः ବରାହ ଦକ୍ଷିଣେ ପାତୁ ନରସିଂହ ନୈରତେ ବାରୁଣ୍ୟାଂ କେଶବ ରକେ ବାୟବ୍ୟାଂ ମଧୁସୂଦନ ଉତ୍ତରେ ଶ୍ରୀଧର ପାତୁ ଈଶାନ୍ୟାଂ ପାତୁ ବାମନ ଊର୍ଦ୍ଧ୍ୱ ଗୋବର୍ଦ୍ଧନ ରକେ ଅଧସ୍ଥାନେ ଚ କେଶବ ଏବଂ ଦଶ ଦିଶୁ ରକେ ବାସୁଦେବ ଜଗତ ଗୁରୁ ଯଜ୍ଞ ସବ୍ରତ ଶଙ୍ଖ ପୁଟେ ଚ ସରସିରୁହ ବାମ ପାଶେ ଗଦା ରକ୍ଷେ ଦକ୍ଷିଣେ ଚ ସୁଦର୍ଶନ ରକ୍ଷେ ଦ୍ରୌପଦୀ ଆଚାର୍ଯ୍ୟ ବ୍ରାହ୍ମଣେ ପାତୁ ବାମନ ଋଗ୍ବେଦ ମଚତ ରକେ ଯଜୁର୍ବେଦ ମଦକ୍ଷଜ ସାମ କୃଷ୍ଣ ତାରକେ ଦଥର୍ବାଣ ତୁ ବାମନ ଯଜମାନ ସପତ୍ନୀକ ପୁଣ୍ଡରୀକ କ୍ଷଣବତ ଉପବିଷ୍ଟାନ୍ତ ଯେବିପ୍ରା ସ୍ଥାନବେ ରକ୍ଷନ୍ତୁ ଶଙ୍କର ରକ୍ଷାୟନ ସର୍ବ ତମ ଭବଂ ଦୟତେ ହରି ରକ୍ଷାଂ ବିନା ତୁ ହୋମ ସୈବ ନିଷ୍ଫଳଂ ଭବେତ୍। ଓಂ ସପ୍ତଜିବାହମହಂ ଓಂ ହ୍ରୀଂ ଶ୍ରୀଂ ହୁଁ ସୁରାଧିପତାୟ କର୍ଣ୍ଣକବର୍ଣ୍ଣାୟ ହିରଣ୍ୟାୟ ସ୍ୱାହା ଇଦಂ ହିରଣ୍ୟାୟ। ଓಂ ହ୍ରୀଂ ଶ୍ରୀଂ ହୁଁ ପିତ୍ୟାଧିଦେବତାୟ ବୈଦୁର୍ଯ୍ୟବର୍ଣ୍ଣାୟ ଓಂ କନକାୟ ସ୍ୱାହା ଇଦಂ କନକାୟ। ଓಂ ହ୍ରୀଂ ଶ୍ରୀଂ ଜଂ ଗନ୍ଧର୍ବାଦେ ଦେବତାୟ ଅରୁଣବର୍ଣ୍ଣାୟ ରକ୍ତାୟ ସ୍ୱାହା ଇଦಂ ରକ୍ତାୟ। ଓಂ ହ୍ରୀଂ ଶ୍ରୀଂ ଜଂ ରକ୍ଷାଧି ଦେବତାୟ ଇନ୍ଦ୍ରନୀଳବର୍ଣ୍ଣାୟ ସୁକୃଷ୍ଣାୟ ସ୍ୱାହା ଇଦಂ ସୁକୃଷ୍ଣାୟ। ଓಂ ହ୍ରୀଂ ଶ୍ରୀଂ ହୁଁ ନାଗାଦେବତାୟ ସ୍ୱାବର୍ଣ୍ଣାୟ ଶତବର୍ଣ୍ଣାୟ ସୁପ୍ରଭାୟ ସ୍ୱାହା ଇଦಂ ସୁପ୍ରଭାୟ। ଓಂ ହ୍ରୀଂ ଶ୍ରୀଂ ପୁଂ ପିଶାଚାଦି ଦେବତାୟ ଜବାପ୍ରଭାୟ ଅତିରିକ୍ତାୟ ସ୍ୱାହା ଇଦಂ ଅତିରିକ୍ତାୟ। ଓಂ ହ୍ରୀଂ ଶ୍ରୀଂ ସୋଂ ଯକ୍ଷାଦି ଦେବତାୟ ବହୁରୂପବର୍ଣ୍ଣାୟ ସ୍ୱାହା ଇଦಂ ବହୁରୂପବର୍ଣ୍ଣାୟ। ଓಂ ସହସ୍ରାର୍ଚିତ ସ୍ୱାହା ଇଦಂ ସହସ୍ରାର୍ଚିତ। ଓଂ ସ୍ୱସ୍ତିପୂର୍ଣ୍ଣାୟ ସ୍ୱାହା ଇଦಂ ସ୍ୱସ୍ତିପୂର୍ଣ୍ଣାୟ। ଓଂ ଉତ୍ତିଷ୍ଠ ପୁରୁଷାୟ ସ୍ୱାହା ଇଦଂ ଉତ୍ତିଷ୍ଠ। ଓଂ ଧୂମ୍ରବର୍ଣ୍ଣାୟ ବିପିନ୍ନେ ସ୍ୱାହା ଇଦଂ ଧୂମ୍ର ବିପିନ୍ନେ। ଓଂ ସପ୍ତଜିହ୍ୱାୟ ସ୍ୱାହା ଇଦଂ ସପ୍ତଜିହ୍ୱାୟ। ଓଂ ଧନୁର୍ଧରାୟ ସ୍ୱାହା ଇଦଂ ଧନୁର୍ଧରାୟ। ଓଂ ବେଦମୁଖ୍ୟାୟ ସ୍ୱାହା ଇଦଂ ବେଦମୁଖ୍ୟାୟ। ଓଂ ଭୂର୍ଭୁବସ୍ୱ ଜାତ ବେଦସେ ସ୍ୱାହା ଇଦଂ ଜାତ ବେଦସେ। ନୂଆଖାଇ। मुख्यमंत्री दिखला कला सब उसको वो छुट्टी कर रहा है। ওম জাতবেদসে স্বাহা ইদং জাতবেদসে। ওম ভূর্ভুবস্ব সপ্তজিহ্বায় স্বাহা ইদং সপ্তজিহ্বায়। ওম হব্যবাহনায় স্বাহা ইদং। ওম অশ্বাদরায় স্বাহা ইদং। ওম বৈশ্যানরায় স্বাহা ইদং। ওম কৌমার তেজসে স্বাহা ইদং। ওম বিশ্বমুখ্যায় স্বাহা ইদং বিশ্বমুখ্যায়। ওম বেদমুখ্যায় স্বাহা ইদং। নবশক্তি হোমঃ ওম পিতায় স্বাহা ইদং। ওম শ্বেতায় স্বাহা ইদং শ্বেতায়। ওম অরুণায় স্বাহা ইদং। ওম কৃষ্ণায় স্বাহা ইদং কৃষ্ণায়। ওম ধূম্রায় স্বাহা ইদং ধূম্রায়। ওম তীব্রায় স্বাহা ইদং তীব্রায়। ওম স্ফুলিঙ্গিন্নে স্বাহা ইদং স্ফুলিঙ্গিন্নে। ওম রুচিরায় স্বাহা ইদং রুচিরায়। ওম জ্বালিন্নে স্বাহা ইদং জ্বালিন্নে। ওং হে বৈশ্যানরগন্ধচন্দ্রযুক্তম কতূরি মুদাঙ্কিত শীতবজাসন পদকৌরবদিনা মালা মল্লিকানে ওং গোবল্যাদি বনস্পতি রসযুক্তং কর্পূর মুদাঙ্কিত নৈবেদ্যা নিবেদয়ামি ভোগর রুগ্রন্ত মাসাদে ওং রং বৈশ্যানদয়াবহ লোহিতা কর্মণ রাজনী সদনী স্বাহায়দম বৈশ্যানরায় স্বাহায়দম বৈশ্যানরায়। ওং গণাধিপতয়ে দেয়া প্রথমত বহুরতে অন্যথা বিপণং কর্ম। ওং গণানন্তা গণপতিঙ্গ হবাময় প্রিয়ানন্তা প্রিয়পতিঙ্গ হবাময় নিধিনন্তা নিধিপতিঙ্গ হবাময় বসো মম অহমজাতি গর্ভদ মাতো মজাসি গর্ভদং স্বাহায়দম গণপতয়ে। ওং গণানন্ত গণপতি হবাময় প্রিয়ানন্ত প্রিয়পতি হবাময় নিধিনন্ত নিধিপতি হবাময় বসো মম। ওং গণানন্ত গণপতি হবাময় প্রিয়ানন্ত প্রিয়পতি হবাময় নিধিনন্ত নিধিপতি হবাময় বসো মম। ওং আকোষ্ণেন নিবেশন মর্ত্যং মর্ত্যং চ হিরণ্যয়ন সবিতারতন দেবদেবং স্বাহায় ভাস্করায়। ওং আকোষ্ণেন বর্তমান নিবেশন মর্ত্যং মর্ত্যং চ হিরণ্যয়ন সবিতারতেন দেবয়াতি ভবনানি পশ্যন স্বাহায় অম্বিকায়। ওং আকোষ্ণেন বর্তমান নিবেশন মর্ত্যং মর্ত্যং চ হিরণ্যয়ন সবিতারতেন দেবদেবনান ভো স্বাহায় ভাস্করায়। ওং তদ্বিষ্ণ পরমপদं সদা পশ্যন্ত সুরয় দিবিব জগतं স্বাহায়দं নারায়ণায়। ওং তদ্বিষ্ণ পরমপদं সদা পশ্যন্ত সুরয় দিবিব জগतं স্বাহায়দं নারায়ণায়। ওং তদ্বিষ্ণ পরমপদं সদা পশ্যন্ত সুরয় দিবিব জগतं স্বাহায়দं নারায়ণায়। ওং তদ্বিষ্ণ পরমপদं সদা পশ্যন্ত সুরয় দিবিব জগतं স্বাহায়দं নারায়ণায়। নারায়ণায় মে সন্তুষ্ট বরদভ। ওং ত্র্যম্বকं যজামহে সুগন্ধে পুষ্টিবর্ধনম রবারুকমিব বন্ধনাৎ মতুর্মুখে অমামৃতাৎ স্বাহায়দমীশ্বরায়। ওং ত্র্যম্বকं যজামহে সুগন্ধে পুষ্টিবর্ধনম রবারুকমিব বন্ধনাৎ মতুর্মুখে অমামৃতাৎ স্বাহায়দমীশ্বরায়। ওং ত্র্যম্বকं যজামহে সুগন্ধে পুষ্টিবর্ধনম রবারুকমিব বন্ধনাৎ মতুর্মুখে অমামৃতাৎ স্বাহায়দম ঈশ্বরায়। ঈশ্বরায় হবে সন্তুষ্ট বরদো ভবঃ। ওং অম্বে অম্বিকে অম্বালিকে নমা নয়তি গচন সুভদ্রা কাম্পিল্লবাসনে স্বাহায়দম দুর্গায়। ওং অম্বে অম্বিকে অম্বালিকে নমা নয়তি গচন সুভদ্রা কাম্পিল্লবাসনে স্বাহায়দম দুর্গায়। ওং অম্বে অম্বিকে অম্বালিকে নমা নয়তি গচন সুভদ্রা কাম্পিল্লবাসনে স্বাহায়দম দুর্গায়। यो होमे সন্তুষ্ট বরদ ভব। ওং ভূর্ভুবস্ব গণেশ্বরায় স্বাহায়দম গণেশ্বরায়। ওং ভূর্ভুবস্ব গণক্রীড়ায় স্বাহায়দম গণক্রীড়ায়। ওং ভূর্ভুবস্ব গণনাথায় স্বাহায়দম গণনাথায়। ওং ভূর্ভুবস্ব গণাধিপায় স্বাহায়দম গণাধিপায়। ওং ভূর্ভুবস্ব একদ্রষ্টায় স্বাহায়দম একদ্রষ্টায়। ওং ভূর্ভুবস্ব বক্রতুণ্ডায় স্বাহায়দম বক্রতুণ্ডায়। ওং ভূর্ভুবস্ব গণবক্রায় স্বাহায়দম গণবক্রায়। ওং ভূর্ভুবস্ব মহোদরায় স্বাহায়দম মহোদরায়। ওং ভূর্ভুবস্ব লম্বোদরায় স্বাহায়দম লম্বোদরায়। ওং ভূর্ভুবস্ব ধূম। धूम्रवर्णाय स्वाहा इदं धूम्रवर्णाय। ओं भोर्भवस विकटाय स्वाहा इदं। ओं भोर्भवस विघ्ननाशकाय। ओं भोर्भवस सुमुखाय। ओं भोर्भवस दुर्मुखाय। ओं भोर्भवस बुध्नाय स्वाहा इदं बुध्नाय। ओं भोर्भवस विघ्नराजाय। ओं भोर्भवस गजाननाय। ओं भोर्भवस भीमाय स्वाहा इदं। ओं भोर्भवस प्रमदाय स्वाहा इदं। ओं भोर्भवस आमोदाय स्वाहा इदं। ओं भोर्भवस सोराननाय। ओं भोर्भवस मध्यतटाय स्वाहा इदं। ओं भोर्भवस हेरम्बाय स्वाहा इदं हेरम्बाय। ओं भोर्भवस सम्बराय स्वाहा इदं सम्बराय। ओं भोर्भवस सम्भवे स्वाहा इदं सम्भवे। ओं भोर्भवस लम्बकर्णाय स्वाहा इदं। ओं भोर्भवस महाबलाय स्वाहा। ओं भोर्भवस नन्दनाय स्वाहा इदं नन्दनाय। ओं भोर्भवसः अलम्पटाय स्वाहा इदं अलम्पटाय। ओं भोर्भवस अभिरवे स्वाहा इदं अभिरवे। ବଲିଉଡ କଣ୍ଟ୍ରାକ୍ଟର ସାଙ୍ଗେ ବସିଛନ୍ତି। କାଟ ଦିଟା ପକ, ଦିଟା ପକ, ଦିଟା ଖଣ୍ଡ ପକ, ମଝିରେ ମଝିରେ ଦିଟା ଖଣ୍ଡ ପଡେ ହେଲା। ସେଇଠି ଥାଇ ସେ କିଛି ଭଲ। ତାଙ୍କ ଘର କୋଉଠି? ତୁମ ଘର କେଉଁ କୋଉଠି? ହାଟଡି। ନା, ତାଙ୍କ ଗାଁ ଭିତରକୁ ପା। ଗାଁ ଭିତରକୁ ତାଙ୍କ ସେଇ ଘର। ଯୋଉ ଥାନାପଟ ବସ୍, ବସ୍, ବସ୍। ଛକ ରାସ୍ତାଟାରେ ସେ। ତାଙ୍କ ଗାଁଟା କଣ? ତୁମ ଗାଁଟା? ହଁ? ଇଞ୍ଚଳ ତ, ହଁ, ଇଞ୍ଚଳ ଦେଇକି ଯାଇଛୁ। ଆଉ ସେ ଲୋକଙ୍କ ଘର ଯାହା କଥା ପଚାରୁଛ, ତାଙ୍କ ଘର କୋଉଠି? ସେ ଗୋଟେ ହାଁ? ତାଙ୍କ ଘର କୋଉଠି? ଓಂ ଭୋର୍ଭୁବସ୍ୱଃ ମେଘନାଦାୟ ସ୍ୱାହା ଇଦಂ ମେଘନାଦାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ଗଣଜୟାୟ ସ୍ୱାହା ଇଦଂ ଗଣଜୟାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱଃ ବିନାୟକାୟ ସ୍ୱାହା ଇଦଂ ବିନାୟକାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ବିରୂପାକ୍ଷାୟ ସ୍ୱାହା ଇଦଂ ବିରୂପାକ୍ଷାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱଃ ଧୀରସ୍ୱରାୟ ସ୍ୱାହା ଇଦଂ ଧୀରସ୍ୱରାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ବରପ୍ରଦାୟ ସ୍ୱାହା ଇଦଂ ବରପ୍ରଦାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ମହାଗଣପତये ସ୍ୱାହା ଇଦଂ ମହାଗଣପତये। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ବୁଦ୍ଧିପ୍ରିୟାୟ ସ୍ୱାହା ଇଦଂ ବୁଦ୍ଧିପ୍ରିୟାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ କ୍ଷିପ୍ରପ୍ରସାଦନାୟ ସ୍ୱାହା ଇଦଂ କ୍ଷିପ୍ରପ୍ରସାଦନାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ରୁଦ୍ରପ୍ରିୟାୟ ସ୍ୱାହା ଇଦଂ ରୁଦ୍ରପ୍ରିୟାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ଗଣାଧ୍ୟକ୍ଷାୟ ସ୍ୱାହା ଇଦଂ ଗଣାଧ୍ୟକ୍ଷାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ଉମାପୁତ୍ରାୟ ସ୍ୱାହା ଇଦଂ ଉମାପୁତ୍ରାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ଅଘନାଶନାୟ ସ୍ୱାହା ଇଦଂ ଅଘନାଶନାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ କୁମାର ଗୁରବେ ସ୍ୱାହା ଇଦଂ କୁମାର ଗୁରବେ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ଈଶାନପୁତ୍ରାୟ ସ୍ୱାହା ଇଦଂ ଈଶାନପୁତ୍ରାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ମୂଷିକବାହନାୟ ସ୍ୱାହା ଇଦଂ ମୂଷିକବାହନାୟ। କାଢ଼ିଦିଅ, କାଢ଼ିଦିଅ। ନେଇକି ବସେ। ସେ କଣ କରେ, ଯୋଉ ଓଠଟାକୁ ଦୂରେଇକି ରଖୁନ, ଓଠଟାକୁ ଲଗେଇ ଦଉଛୁ ମାଇକ୍ରୋଫୋନ, କରେଣ୍ଟ ମାରିବ। ସେ ଲଗେଇ ଦଉଛି ପୁରା ମୁହଁରେ। ଦୂର ରଖ, ସେ କେତେ ଶୁଭିବ। ଏତିକି ଆଉ ହଉ। 16-17 ବର୍ଷ। 9 ବର୍ଷର ବ୍ରତ ହଉଛନ୍ତି ବ୍ରାହ୍ମଣ ପିଲା ଉପରେ। ତୁମ ପୁଅର କେତେ ବୟସ କୁହନି? ତମ ପୁଅ ପେସେଣ୍ଟ ତାକୁ ଦେଖ, ତାଙ୍କ ପେସେଣ୍ଟ ଦେଖ। ତାର ଜଳୁଛି। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ସିଦ୍ଧିପ୍ରିୟାୟ ସ୍ୱାହା ଇଦଂ ସିଦ୍ଧିପ୍ରିୟାୟ। ଓಂ ଭୋର୍ଭୁବସ୍ୱ ସିଦ୍ଧିପତये ସ୍ୱାହା ଇଦಂ।